हाँ महोदय, श्रूयते वा? नमस्कार, श्रूयते वा? हा इदानीं श्रूयते। हा, इदानीम् अत्रापि श्रूयते. मम पार्श्वे, मम सङ्गणके दोषः आसीत्, इदानीं सम्यक् अस्ति. अस्तु, भवती सूचीम् उपरि नयतु. यत्र कुत्र? उपनयन अण्डर् स्को तत्र तत्र नुदतु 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 क्लिक्. इदानीं अत्र पश्यामि. सॉन्ग्स इति दृश्यते, हा, एतत्तु पश्यति वा? प्राचीनम् अस्ति. एतत् कथं जातम् एवं? कथं जातं तदेव पृच्छामि। तत्र उपरि vscode.dev इति लिखितमस्ति खलु, तत्र नयतु, पश्यामः. कुत्र? उपरि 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 इतोपि उपरि उपरि अड्रेस् बार् उपरि इतोपि उपरि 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 इतोपि उपरि इतोपि उपरि. हा, तत्र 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 क्लिक् करोतु. उपरि, हा, तत्रैव. न, तत्र न, तत्र न, तत्र न, न, पुनः ब्रौसर् मध्ये गच्छतु. हा, उपरि नयतु. हा, तत्र तत्र न, अधः अधः किञ्चित् अधः. अध हा, तत्रैव. अनोटेट इति। हा, तत्र क्लिक् करोतु. हाँ, न, पुनः सम्यक् किञ्चित् उपरि नीत्वा क्लिक् करोतु. कुत्र? अथवा किं करोतु, रिमोट् कण्ट्रोल् रिक्वेस्ट् करोतु, तिष्ठतु. ओके। किं रिक्वेस्ट् अप्रूव। अक्सेप्ट् कृतवती वा? अत्र किमपि किमपि दर्शयति. ओह शिट, व्हाट इज हैपनिंग हियर? न, तत्र न कर्तुं शक्यते। ओपन् करोतु. Why am I not able to do it? उपरि न कर्तुं। Zoom US dot app would like to control this computer using accessibility features इति दृश्यते वा? इति अस्ति, परन्तु क्लिक तत्र कर्तुं न मम शक्नोति. कर्सर। हा, एस्केप् करोतु, एस्केप् करोतु. कीबोर्ड् मध्ये एस्केप् बटन् अस्ति खलु, तद् नुदतु. सब तत् कृतं मया। आमाम्। हा, इदानीं, हा, समीचीनं. आम् आम् Zoom dot US enable करोतु तत्र accessibility मध्ये. दक्षिणपार्श्वे, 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 न, न, केन्सल् केन्सल् एस्केप्. हा, तत्र उपरि Zoom dot US इति दृश्यते वा? तस्य आम् दक्षिणपार्श्वे. अस्तु अस्तु। आम् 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 हा, इदानीं पुनः अत्र आगच्छतु ब्रौसर् मध्ये, आम् अथवा अहमेव ब्रौसर् मध्ये आगच्छतु. आम् दृश्यते वा? इदानीं क्षणम्, एतद् रिमोट् कण्ट्रोल्. हा, अस्तु, पश्यामः. एतत् पुरातन वर्षन् अस्ति। ज़ूम् वा? न न न अस्तु अस्तु, अवगतं, सञ्चिका फैन् या फैन्. दृश्यते। अस्तु, हा, इरेस एवं किम् एतत्? अस्तु, कल्पान्तरं ट्री कण्टेण्ट्. एतत् कथम् एवं जातं? रिफ्रेश् करोमि. किमपि विचित्रं जातम्. अस्तु, एवं यद् विपरीतं जातं तदनन्तरं भवती किमपि न परिष्कृतवती खलु? न, किमपि न। समीचीनं, तर्हि एतद् अण्डु करोमि. पश्यतु, अत्र डिस्कार्ड् चेञ्जस् इति अस्ति. स्पष्टं वा? तद् डिस्कार्ड् करोमि. डिस्कार्ड् चेञ्जस् इदानीं यथा पूर्वं जातं. ओ, क्षम्यताम्, एतद् न, एतद् उपरि. हा, इदानीं सम्यक् अस्ति खलु? इदानीं सम्यक्। मम सम्यक् अस्ति. एका एव सञ्चिका तत् भवेत् इति मम। हा, तत् कथम् अभवत्, किमर्थम् अभवत् इति न स्पष्टं. मम ऊहः अस्ति
प्रायेण अत्र किमपि कीलकं वर्तते यस्य अनवधानेन भवती नोदनं कृतवती अतः प्राचीनं किमपि आगतम् इति मम ऊह कथम् इति स्पष्टतया न ज्ञायते पश्यामः एतद् अस्ति खलु प्रायेण इदानीं अत्र ओपन् फैल् इति किमपि कृतम् इदानीं पश्यतु, पुरातनं वामपार्श्वे अस्ति, आमामाम् इदानीं सम्यक् पुरातनं अस्ति इदानीं सम्यक् अस्ति नूतनं. तद् पूर्वं यत् किमपि भवती पुल् रिक्वेस्ट् प्रेषितवती तस्मिन् किं किम् आसीत् इति इदानीम् अहम् एतद् नुदित्वा एतद् दृश्यते खलु तद् नुदित्वा अत्र आगत्य पश्यन् अस्मि अहम् अनुमातुं प्रयत्नं कुर्वन् अस्मि परन्तु न ज्ञायते भवती कथं तादृशं पुरातनवर्जनम् आनीतवती इति परन्तु चिन्ता मम नास्ति मम प्रश्न इदानीं प्रश्न अस्ति, वदतु कुत्र कुत्र कार्यं करणीयम् इति. इदानीं एतत् क्लोस् स्क्रीन् कृत्वा अत्र कार्यं करणीयं तद् आगच्छति चेत् क्लोस् करोतु तादृशं किमपि आगच्छति पुनः इदानीं एकवारं दर्शयतु कृपया. दर्शयामि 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 इदानीम् अहं किमपि परिवर्तयामि अस्तु वा किं परिवर्तितम् अत्र वामपार्श्वे आगतम् एतत् तद् तद् नुदामि चेत् एतत् कम्पेरिसन् दर्शयति भवत्या एतद् एताः पङ्क्तयः नोदनीयं किं नोदनीयम्? अत्र अस्य उपरि नुदितवान् तद् नुदामि चेत् एतद् उद्घाटितं भवति तत्र किं परिवर्तितम् इति दर्शयति अत्रापि परिवर्तयितुं शक्नोति भवती तद् एतद् त्रीणि अक्षराणि अपि च चत्वारः पङ्क्तयः भवता योजित भवत्या योजिताः इति दर्श्यन्ते एवमपि परिवर्तनं शक्यं मम सूचना अस्ति तत् तथा अकृत्वा एतद् सम्पूर्णतया पिधाय पुनः अत्र गत्वा अत्र समीचीनतया उपनयन इति उद्घाटितमस्ति तत्रैव गत्वा सुखेन परिवर्तयतु इति अस्तु तत् अस्तु. केवलं परीक्षणार्थम् उपयोगाय भवति पश्यतु अत्र परीक्षणार्थम् अत्र गच्छति चेत् किमपि परिवर्तितं चेत् अस्तु उदाहरणार्थम् अत्र 616 इति अस्ति तद् न समीचीनं तथा फुट्नोट् न लिखामः एवम् आदौ केरेट्स् अवगतं खलु अपि च अत्र फुट्नोट् विवरणानि तदपि परिवर्तनीयानि अत्र कथं स्यात् एवं तदनन्तरं एवं तदनन्तरं तत्सर्वं करणीयमेव. आम् तद् डाट् करणीयं समीचीनम् एवमस्ति खलु इदानीं परिवर्तनं मया किं परिवर्तितम् इति प्रायेण भवती एकवादनानन्तरम् आगत्य द्रष्टुमिच्छति यतोहि भवत्या विस्मृतं किं परिवर्तितं किं न इति तदा एतद् नुदित्वा भवती परीक्षितुं शक्नोषि अत्र केरेट् स्थापितम् इति हैलैट् भवति अपि च अस्तु अधः अस्तु. गच्छति चेत् एतत् परीक्षणार्थम् उपयोगाय अस्ति इति केवलं परीक्षणार्थं, पुनः तत् अत्र पिधानाय किं किं करणीयं क्लियर् इति पिधानाय वा? अत्र सूचीम् अत्र उपरि नीत्वा क्लोस् तावदेव क्लोस् क्लोस् अस्तु. मम चिन्तनमस्ति प्रायेण भवती अत्र किमपि न कथं किमपि नुदित्वा भवती प्राचीनवर्षणम् आनीतवती स एव दोषः परन्तु सर्वाणि परिवर्तनानि निष्कासनीयानि चेत् अत्र डिस्कार्ड् चेञ्जस् इति अस्ति तत् प्रयोक्तुं शक्नोति अस्तु. अत्र नोदनेन किं भवति? अत्र कुत्र ब्लू ब्लू एरो इति. एतद् वा तत्र नोदनेन एतद् पुनः उद्घाटनं तद् आगच्छति. आम् आम् तद् पुनः क्लोस् कर्तुं शक्यते अस्तु. अपि तु तत्र सर्वाः सञ्चिकाः द्रष्टव्या चेत् किं करणीयम्? ओ तद् अत्र अत्र आगन्तव्यम् एवं तत्र अस्तु अस्तु. आम् पृष्टं वा अस्तु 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 अपि च भवती फाण्ट् इत्यादिकं परिवर्तयितुं शक्नोति इति जानाति भवान् उक्तवान्. आम् समीचीनम् अन्ये केचन सन्ति वा प्रश्नाः न न न न अस्तु तावदेव. शोभनं शोभनम् अपि तु सेव् करणीयम् इति न न नास्ति आवश्यकम्. सेव् करणीयमिति नास्ति अत्र किमपि यतोहि पश्यामि यत्र किमपि एवं कृत्वा सेव् इति करोमि तिष्ठतु न किञ्चित् कमाण्ड् डेस् इति भवती एव करोतु पश्यामः कमाण्डेस् किमपि न दृश्यते न दृश्यते इदानीं. खलु अस्तु तादृशं सेव् इति किमपि नास्ति इति मन्ये इदानीं पङ्क्तिद्वयम् अत्र योजितवान् पश्यामः एतद् किमपि न कमिट् कृतवान् एतद् न कमिट् कृतवान् चेत् एतत् सर्वं गच्छति वा इति पश्यामः एतद् रीलोड् करोमि ओ परिवर्तनानि स्वयमेव रक्षितानि इति प्रतिभाति अहम् एकं मेण्टर् निष्कास्य लैन् निष्कास्य पुनः रिफ्रेश् करोमि
तर्हि सेफ् सेव् अभवत्, हा अभवत्. अभवत्, आम् आम् तर्हि चिन्ता नास्ति. अस्तु. अस्तु, सन्ति वा अन्ये प्रश्नाः? न न न सन्ति. अस्तु, अस्तु, तर्हि विरमामि सद्यः. आम् आम् धन्यवादः. भवत्या सम्यक् सूचितं, तद्विचित्रमेव, मया न ज्ञातम् एवम् अभवत् इति. सद्यः किं करणीयं? डिव प्रिमोट् कण्ट्रोल्. अस्तु, अस्तु.